भ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशगुर्धोधन्वगुर्धश्च वो नमो नमः मृगयेभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च पिविष्टाय च नमामि इडुष्टमाय चेशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरिसीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च सीभ्याय च नमूर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुषेनाय चाशुरुधाय च नमः शूराय चापभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्टवे च प्रभृजाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शिदमते च नमस्तीक्ष्णे च वे च विधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः सूर्याय च सस्याय च नमो नाभ्याय च विष्णाय च नमः काव्याय च सत्याय च नमः वश्याय च हर्षाय च नमो मेघ्याय च विद्याय च मेघ्याय च आप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च हर ओम हर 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 ओमाय च रुद्राय च नमः साम्राय च गुणाय च नमः चिन्ताय च पशुपतये नमो रुद्राय च भीमाय च नमो अग्रे गणाय गुरे गणाय च नमो हन्ते हरणीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः स्थानाय नमः शम्भवे नमः योगवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च पूज्याय च नमः कार्याय च आर्याय च नमः वक्रणाय च वक्तरणाय च नमः आद्याय च आद्याय च नमः शक्ताय च वेण्याय च नमः गत्याय च वाक्याय च नमः यज्ञाय च वाक्याय च नमः कुंशलाय च क्षीराय च नमः कपर्दिने च पुरस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तर्याय च येक्ष्याय च नमः काट्याय च लक्ष्मरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पांसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्याय च ऊर्म्याय च नमः कर्ण्याय च नमः सत्याय च नमो ब्रह्मणाय च चाहते च नमः अक्षतते च प्रक्षतते च नमः वक्तिरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षेणकेभ्यो नमः आनिर्हतेभ्यो नमः।